ಸರ್ವತ್ರ ಗೋವಿಂದನಾಮ ಸಂಕೀರ್ತನಂ ಗೋವಿಂದ கோவிந்த. தசகம் 49. கண்ணன் பிருந்தாவனத்திற்கு செல்லல். பவத் பிரபாவா விதுராஹி கோபாஹ भवत् प्रभावा विदुराहि गोपाः भवत् प्रभावा विदुराहि गोपाः तरुप्रभातादिकमत्र गोष्ठे तरुप्रपातादिकमत्र गोष्ठे तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पादगणं विशङ्क्य अहेतुमुत्पातगणं विशङ्क्य अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुः प्रयातुमन्यत्र मनोवितेनुः प्रयातुमन्यत्र मनोवितेनुः तत्रोपनन्दाभिधगोपवर्यः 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 जगौ भवत्प्रेरणयैव नूनम् जगौ भवत्प्रेरणयैव नूनम् जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञम् इतः प्रतीच्यां विपिनं मनोज्ञम् इतः प्रतीच्यां विपिनं मनोज्ञम् वृन्दावनं नाम विराजतीति वृन्दावनं नाम विराजतीति वृन्दावनं नाम विराजतीति बृहद्वनं तत् खलु नन्दमुख्याः बृहद्वनं तत् खलु नन्दमुख्याः बृहद्वनं तत् खलु नन्दमुख्याः विधाय गौष्ठीनमदक्षणेन विधाय गौष्ठीनमदक्षणेन विधाय गौष्ठीनमदक्षणेन त्वदन्विदत्वज्जननी निविष्ट त्वदन्वितत्वज्जननी निविष्ट त्वदन्वितत्वज्जननी निविष्ट गरिष्ठयानानुगता विचेलुः गरिष्ठयानानुगता विचेलुः गरिष्ठयानानुगता विचेलुः अनो मनोञ्जध्वनिधेनुभाले अनो मनोज्ञध्वनिधेनुपाली अनो मनोज्ञध्वनितेनुपाली कुरप्रणादान्तरतो वधूभिः खुरप्रणादान्तरतो वधूभिः खुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि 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 प्रपीयनान्यायतमार्गदैर्घ्यम् प्रपीयनाज्ञायतमार्गदैर्घ्यम् प्रपीयनाज्ञायतमार्गदैर्घ्यम् निरीक्ष्य वृन्दावनमीश नन्दत् निरीक्ष्य वृन्दावनमीश नन्दत् निरीक्ष्य वृन्दावनमीश नन्दत् प्रशूनकुन्द प्रमुखद्रुमौघम् प्रसूनकुन्द प्रमुखद्रुमौघम् प्रसूनकुन्द प्रमुखद्रुमौघम् अमोदताशाद्वलसान्द्रलक्ष्म्या अमोदताशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमभुष्टशोभम् हरिन्मणिकुट्टिमपुष्टशोभम् हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेषु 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 अशेषगोपेषु सुखादिशेषु
अशेषगोपेषु सुखासितेषु अशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली वनश्रियं गोपकिशोरपाली वनश्रियं गोपकिशोरपाली विमिश्रितपर्यगलोकदास्त्वं विमिश्रितपर्यगलोकथास्त्वं विमिश्रितपर्यगलोकथास्त्वम् अरालमार्गागतनिर्मलापाम् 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 मरालगूझाकृतनर्मलापाम् मरालकूजाकृतनर्मलापाम् मरालकूजाकृतनर्मलापाम् निरन्तरस्मेरसरोजवक्त्राम् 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 कलिन्धकन्यां समलोकयस्त्वम् कलिन्दकन्यां समलोकयस्त्वम् कलिन्दकन्यां समलोकयस्त्वम् मयूरकेखा शतलोपनीयम् मयूरकेकाशतलोभनीयम् मयूरकेकाशतलोभनीयम् मयूकमाला शपलं मणीनाम् मयूखमाला शबलं मणीनाम् मयूखमाला शबलं मणीनाम् विरिञ्चलोकस्पृशमुच्चशृङ्गैः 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 गिरिं च गोवर्धनमैक्षदास्त्वम् गिरिं च गोवर्धनमैक्षतास्त्वम् गिरिं च गोवर्धनमैक्षतास्त्वम् समं ततो गोपकुमारकैस्त्वम् समं ततो गोपकुमारकैस्त्वम् समं ततो गोपकुमारकैस्त्वम् समं ततो यत्र वनान्तमागाः समन्ततो यत्र वनान्तमागाः समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः ततस्ततस्तां कुटिलामपश्यः ततस्ततस्तां कुटिलामपश्यः कलिन्तजां राघवतीमिवैकाम् कलिन्दजां राघवतीमिवैकाम् कलिन्दजां राघवतीमिवैकाम् तथापि तेऽस्मिन् विपिने पशव्ये तथाविदेऽस्मिन् विपिने पशव्ये तथाविदेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे समुत्सुको वत्सगणप्रचारे समुत्सुको वत्सगणप्रचारे चरन् स रामोऽथ कुमारकैस्त्वम् चरन् स रामोऽथ कुमारकैस्त्वम् चरन् स रामोऽथ कुमारकैस्त्वम् समीरगेहाधिपपाहि रोगात् समीरगेहाधिपपाहि रोगात् समीरगेहाधिपपाहि रोगात् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।